श्री सरस्वत्यै नमः। श्री शाम्ब सदाशिवाय नमः। अथ श्री संकष्टहरणं श्री गणेशाष्टकम्। ॐ अस्य श्री संकष्टहर स्तोत्र मंत्रस्य श्री महागणपतिर्देवता संकष्टहरणार्थे गणेशाष्टकं पाठे विनियोगः। ॐ ओंकाररूपं चहमिति च परं यत्स्वरूपं तुरीयम् त्रैगुण्यातीतलीलं कलयति मनसस्तेजसिन्दूरमूर्तिम् योगीन्द्रैर्ब्रह्मरन्ध्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं गणेशं गजमुखमभितो व्यापकं चिन्तयामि। वं विघ्नराजं भजति निजभुजे दक्षिणे न्यस्ततुण्डं क्रं क्रोधमुद्रा दलितरिपुबलं कल्पवृक्षस्य मूले दं दन्तमेकं दधति मुनिमुखं कामधेन्वा धं धारयन्तं धनदमतिधियं सिद्धिबुद्धिद्वितीयं तुङ्गरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तं क्लीं कारनाथं गलितमदमिलल्लोलमत्तालिमालम् ह्रीं कारपिङ्गं सकलमुनिवरध्येयमुण्डं च शुण्डं श्रीं श्रयन्तं निखिलनिधिकुलं नौमि हेरम्बबिम्बम् लौङ्कारमाध्यं प्रणमयमिव पदं मन्त्रमुक्तावलीनां शुद्धं विघ्नेशबीजं शशिकरसदृशं योगिनां ध्यानगम्यं दं दामरूपं दलितभवभयं सूर्यकोटिप्रकाशम् यं यज्ञनाथं जपति मुनिवरो बाह्यमभ्यन्तरं च हुं हेमवर्णं श्रुतिगणितगुणं शूर्पकर्णं कृपालुं ध्येयं सूर्यस्य बिम्बं ह्यरति च विलसत्सर्पयज्ञोपवीतम् स्वाहा हुं फट् नमोऽन्तैष्ठफट्सहितैः पल्लवैः सेव्यमानम् मन्त्राणां सप्तकोटिप्रगुणितमहिमा धर्मीशं प्रपद्यै पूर्वं पीठं त्रिकोणं तदुपरि रुचिरं षट्कपत्रं पवित्रम् यस्योर्ध्वं शुद्धरेखा वसुदलकमलं वाश्वतेजश्चतुस्रं मध्यं हुङ्कारबीजं तदनु भगवतः स्वाङ्गषट्कं षडस्त्रे अष्टौ शक्तिश्च सिद्धिर्बहुलगणपतिर्विष्टरसाष्टकं च धर्माद्यष्टौ प्रसिद्धा दश दिशि विदिता वाद्भजाल्यः कपालम् तस्य क्षेत्राधिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम् एवं यो भक्तियुक्तो जपति गणपतिर्पुष्पधूपाक्षताद्यैर्
नैवेद्यैर्मोदकानां स्तुतियुतविलसद्गीतवादितृनादैः राजानस्तस्य भृत्या इव युवतिकुलं दाशुवत् सर्वदास्ते लक्ष्मीः सर्वाङ्गयुक्ता श्रयति च सदनं किङ्कराः सर्वलोकाः पुत्राः पुत्यः पवित्रारणभुवि विजयी द्योतवादेऽपि वीरो यस्येषो विघ्नराजो निवसति हृदये भक्तिभाग्यस्य रुद्रः यस्येषो विघ्नराजो निवसति हृदये भक्तिभाग्यस्य रुद्रः यस्येषो विघ्नराजो निवसति हृदये भक्तिभाग्यस्य रुद्रः इति संकष्टहरणं गणेशाष्टकस्तोत्रं सम्पूर्णम्। ॐ अस्य श्रीसंकष्टहरस्तोत्रमन्त्रस्य श्रीमहागणपतिर्देवता संकष्टहरणार्थे गणेशाष्टकं पाठे विनियोगः। ॐ ओंकाररूपं चहमिति च परं यत्स्वरूपं तुरीयम् त्रैगुण्यातीतलीलं कलयति मनसस्तेजसिन्दूरमूर्तिम् योगीन्द्रैर्ब्रह्मरन्ध्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं गणेशं गजमुखमभितो व्यापकं चिन्तयामि। वं विघ्नराजं भजति निजभुजे दक्षिणे न्यस्ततुण्डम् क्रं क्रोधमुद्रा दलितरिपुबलं कल्पवृक्षस्य मूले दं दन्तमेकं दधति मुनिमुखं कामधेन्वा धं धारयन्तं धनदमतिधियं सिद्धिबुद्धिद्वितीयम् तुङ्गरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तं क्लीं कारनाथं गलितमदमिलल्लोलमत्तालिमालम् ह्रीं कारपिङ्गं सकलमुनिवरध्येयमुण्डं च शुण्डम् श्रीं श्रयन्तं निखिलनिधिकुलं नौमि हेरम्बबिम्बम् लौङ्कारमाध्यं प्रणमयमिव पदं मन्त्रमुक्तावलीनां शुद्धं विघ्नेशबीजं शशिकरसदृशं योगिनां ध्यानगम्यम् दं दामरूपं दलितभवभयं सूर्यकोटिप्रकाशम् यं यज्ञनाथं जपति मुनिवरो बाह्यमभ्यन्तरं च हुं हेमवर्णं श्रुतिगणितगुणं शूर्पकर्णं कृपालुम् ध्येयं सूर्यस्य बिम्बं ह्यरति च विलसत् सर्पयज्ञोपवीतम् स्वाहा हुं फट् नमोऽन्तैष्ठफट्सहितैः पल्लवैः सेव्यमानम् मन्त्राणां सप्तकोटिप्रगुणितमहिमा धर्मीशं प्रपद्यै पूर्वं पीठं त्रिकोणं तदुपरि रुचिरं षट्कपत्रं पवित्रम्
यस्योर्ध्वं शुद्धरेखा वसुदलकमलं वाश्वतेजश्चतुस्रं मध्यं हुङ्कारबीजं तदनु भगवतः स्वाङ्गषट्कं षडस्त्रे अष्टौ शक्तिश्च सिद्धिर्बहुलगणपतिर्विष्टरसाष्टकं च धर्माद्यष्टौ प्रसिद्धा दश दिशि विदिता वाध्वजाल्यः कपालम् तस्य क्षेत्राधिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम् एवं यो भक्तियुक्तो जपति गणपतिर्पुष्पधूपाक्षताद्यैर्नैवेद्यैर्मोदकानां स्तुतियुतविलसद्गीतवादितृनादैः राजानस्तस्य भृत्या इव युवतिकुलं दाशवत् सर्वदास्ते लक्ष्मीः सर्वाङ्गयुक्ता श्रयति च सदनं किङ्कराः सर्वलोकाः पुत्राः पुत्यः पवित्रा रणभुवि विजयी द्योतवादेऽपि वीरो यस्येषो विघ्नराजो निवसति हृदये भक्तिभाग्यस्य रुद्रः यस्येषो विघ्नराजो निवसति हृदये भक्तिभाग्यस्य रुद्रः यस्येषो विघ्नराजो निवसति हृदये भक्तिभाग्यस्य रुद्रः इति संकष्टहरणं गणेशाष्टकस्तोत्रं सम्पूर्णम्। ॐ अस्य श्रीसङ्कष्टहरस्तोत्रमन्त्रस्य श्रीमहागणपतिर्देवता संकष्टहरणार्थे गणेशाष्टकं पाठे विनियोगः। ॐ ओंकाररूपं चहमिति च परं यत्स्वरूपं तुरीयम् त्रैगुण्यातीतलीलं कलयति मनसस्तेजसिन्दूरमूर्तिम् योगीन्द्रैर्ब्रह्मरन्ध्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं गणेशं गजमुखमभितो व्यापकं चिन्तयामि। वं विघ्नराजं भजति निजभुजे दक्षिणे न्यस्ततुण्डम् क्रं क्रोधमुद्रा दलितरिपुबलं कल्पवृक्षस्य मूले दं दन्तमेकं दधति मुनिमुखं कामधेन्वा धं धारयन्तं धनदमतिधियं सिद्धिबुद्धिद्वितीयम् तुङ्गरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तं क्लीं कारनाथं गलितमदमिलल्लोलमत्तालिमानम् ह्रीं कारपिङ्गं सकलमुनिवरध्येयमुण्डं च शुण्डम् श्रीं श्रयन्तं निखिलनिधिकुलं नौमि हेरम्बबिम्बम् लौङ्कारमाद्यं प्रणमयमिव पदं मन्त्रमुक्तावलीनां शुद्धं विघ्नेशबीजं शशिकरसदृशं योगिनां ध्यानगम्यम् दं दामरूपं दलितभवभयं सूर्यकोटिप्रकाशम्
यं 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 यज्ञनाथं जपति मुनिवरो बाह्यमभ्यन्तरं च हुं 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 हेमवर्णं श्रुतिगणितगुणं शूर्पकर्णं कृपालुं ध्येयं सूर्यस्य बिम्बं ह्यरति च विलसत् सर्पयज्ञोपवीतम् स्वाहा हुं फट् नमोऽन्तैष्ठ फट् सहितै पल्लवैः सेव्यमानम् मन्त्राणां सप्तकोटिप्रगुणितमहिमा धर्मीशं प्रपद्यै पूर्वं पीठं त्रिकोणं तदुपरि रुचिरं षट्कपत्रं पवित्रम् यस्योर्ध्वं शुद्धरेखा वसुदलकमलं वाश्वतेजश्चतुस्रं मध्यं हुङ्कारबीजं तदनु भगवतः स्वाङ्गषट्कं षडस्त्रे अष्टौ शक्तिश्च सिद्धिर्बहुलगणपतिर्विष्टरसाष्टकं च धर्माद्यष्टौ प्रसिद्धा दश दिशि विदिता वाध्वजाल्यः कपालम् तस्य क्षेत्राधिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम् एवं यो भक्तियुक्तो जपति गणपतिर्पुष्पधूपाक्षताद्यैर्नैवेद्यैर्मोदकानां स्तुतियुतविलसद्गीतवादित्रनादैः राजानस्तस्य भृत्या इव युवतिकुलं दाशुवत् सर्वदास्ते लक्ष्मीः सर्वाङ्गयुक्ता श्रयति च सदनं किङ्कराः सर्वलोकाः पुत्राः पुत्यः पवित्रा रणभुवि विजयी द्योतवादेऽपि वीरो यस्येषो विघ्नराजो निवसति हृदये भक्तिभाग्यस्य रुद्रः यस्येषो विघ्नराजो निवसति हृदये भक्तिभाग्यस्य रुद्रः यस्येषो विघ्नराजो निवसति हृदये भक्तिभाग्यस्य रुद्रः इति संकष्टहरणं गणेशाष्टकस्तोत्रं सम्पूर्णम्। ॐ अस्य श्रीसङ्कष्टहरस्तोत्रमन्त्रस्य श्रीमहागणपतिर्देवता संकष्टहरणार्थे गणेशाष्टकं पाठे विनियोगः। ॐ ॐ ओंकाररूपं चहमिति च परं यत्स्वरूपं तुरीयम् त्रैगुण्यातीतलीलं कलयति मनसस्तेजसिन्दूरमूर्तिम् योगीन्द्रैर्ब्रह्मरन्ध्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखमभितो व्यापकं चिन्तयामि। वं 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 विघ्नराजं भजति निजभुजे दक्षिणे न्यस्ततुण्डम् क्रं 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 क्रोधमुद्रा दलितरिपुबलं कल्पवृक्षस्य मूले दं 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 दन्तमेकं दधति दधति मुनिमुखं कामधेन्वा धं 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 धारयन्तं धनदमतिधियं सिद्धिबुद्धिद्वितीयम् तुं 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 तुङ्गरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तं क्लीं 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 कारनाथं गलितमदमिलल्लोलमत्तमोदकम्
मत्तालिमालम् ह्रीं ह्रीं ह्रीङ्कारपिङ्गं सकलमुनिवरध्येयमुण्डं च शुण्डम् श्रीं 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 श्रयन्तं निखिलनिधिकुलं नौमि हेरम्बबिम्बम् लौं लौं लौङ्कारमाद्यं प्रणमयमिव पदं मन्त्रमुक्तावलीनां शुद्धं विघ्नेशबीजं शशिकरसदृशं योगिनां ध्यानगम्यं दं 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 दामरूपं दलितभवभयं सूर्यकोटिप्रकाशम् यं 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 यज्ञनाथं जपति मुनिवरो बाह्यमभ्यन्तरं च हुं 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 हेमवर्णं श्रुतिगणितगुणं शूर्पकर्णं कृपालुं ध्येयं सूर्यस्य बिम्बं ह्यरति च विलसत् सर्पयज्ञोपवीतम् स्वाहा हुं फट् नमोऽन्तैष्ठफट्सहितैः पल्लवैः सेव्यमानम् मन्त्राणां सप्तकोटिप्रगुणितमहिमाधर्मीशं प्रपद्यै पूर्वं पीठं त्रिकोणं तदुपरि रुचिरं षट्कपत्रं पवित्रम् यस्योर्ध्वं शुद्धरेखा वसुदलकमलं वाश्वतेजश्चतुस्रं मध्यं हुङ्कारबीजं तदनु भगवतः स्वाङ्गषट्कं षडस्त्रे अष्टौ शक्तिश्च सिद्धिर्बहुलगणपतिर्विष्टरसाष्टकं च धर्माद्यष्टौ प्रसिद्धा दश दिशि विदिता वाग्ध्वजाल्यः कपालम् तस्य क्षेत्राधिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम् एवं यो भक्तियुक्तो जपति गणपतिर्पुष्पधूपाक्षताद्यैर्नैवेद्यैर्मोदकानां स्तुतियुतविलसद्गीतवादित्रनादैः राजानस्तस्य भृत्या इव युवतिकुलं दाशुवत् सर्वदास्ते लक्ष्मीः सर्वाङ्गयुक्ता श्रयति च सदनं किङ्कराः सर्वलोकाः पुत्राः पुत्यः पवित्रा रणभुवि विजयी द्योतवादेऽपि वीरो यस्येषो विघ्नराजो निवसति हृदये भक्तिभाग्यस्य रुद्रः यस्येषो विघ्नराजो निवसति हृदये भक्तिभाग्यस्य रुद्रः यस्येषो विघ्नराजो निवसति हृदये भक्तिभाग्यस्य रुद्रः इति संकष्टहरणं गणेशाष्टकस्तोत्रं सम्पूर्णम्। ॐ अस्य श्रीसंकष्टहरस्तोत्रमन्त्रस्य श्रीमहागणपतिर्देवता संकष्टहरणार्थे गणेशाष्टकं पाठे विनियोगः। ॐ ॐ ओंकाररूपं चहमिति च परं यत्स्वरूपं तुरीयम् त्रैगुण्यातीतलीलं कलयति मनसस्तेजसिन्दूरमूर्तिम् योगीन्द्रैर्ब्रह्मरन्ध्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं
गजमुखमभितो व्यापकं चिन्तयामि। वं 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 विघ्नराजं भजति निजभुजे दक्षिणे न्यस्ततुण्डम्। क्रं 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 क्रोधमुद्रा दलितरिपुबलं कल्पवृक्षस्य मूले। दं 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 दन्तमेकं दधति दधति मुनिमुखं कामधेन्वा। धं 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 धारयन्तं धनदमतिधियं सिद्धिबुद्धिद्वितीयम्। तुं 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 तुङ्गरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तं। क्लीं क्लीं क्लींकारनाथं गलितमदमिलल्लोलमत्तालिमालम्। ह्रीं ह्रीं ह्रींकारपिङ्गं सकलमुनिवरध्येयमुण्डं च शुण्डम्। श्रीं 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 श्रयन्तं निखिलनिधिकुलं नौमि हेरम्बबिम्बम्। लौं लौं लौङ्कारमाद्यं प्रणम्यमिव पदं मन्त्रमुक्तावलीनां। शुद्धं विघ्नेशबीजं शशिकरसदृशं योगिनां ध्यानगम्यम्। दं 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 दामरूपं दलितभवभयं सूर्यकोटिप्रकाशम्। यं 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 यज्ञनाथं जपति मुनिवरो बाह्यमभ्यन्तरं च। हुं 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 हेमवर्णं श्रुतिगणितगुणं शूर्पकर्णं कृपालुम्। ध्येयं सूर्यस्य बिम्बं ह्यरति च विलसत्सर्पयज्ञोपवीतम्। स्वाहा हुं फट् नमोऽन्तैष्ठफट्सहितैः पल्लवैः सेव्यमानम्। मन्त्राणां सप्तकोटिप्रगुणितमहिमा धर्मीशं प्रपद्यै। पूर्वं पीठं त्रिकोणं तदुपरि रुचिरं षट्कपत्रं पवित्रम्। यस्योर्ध्वं शुद्धरेखा वसुदलकमलं वाश्वतेजश्चतुस्रम्। मध्यं हुङ्कारबीजं तदनु भगवतः स्वाङ्गषट्कं षडस्त्रे। अष्टौ शक्तिश्च सिद्धिर्बहुलगणपतिर्विष्टरसाष्टकं च। धर्माद्यष्टौ प्रसिद्धा दश दिशि विदिता वाध्वजाल्यः कपालम्। तस्य क्षेत्राधिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम्। एवं यो भक्तियुक्तो जपति गणपतिर्पुष्पधूपाक्षताद्यैर्नैवेद्यैर्मोदकानां स्तुतियुतविलसद्गीतवादित्रनादैः। राजानस्तस्य भृत्या इव युवतिकुलं दाशवत् सर्वदास्ते। लक्ष्मीः सर्वाङ्गयुक्ता श्रयति च सदनं किङ्कराः सर्वलोकाः। पुत्राः पुत्यः पवित्रा रणभुवि विजयी द्योतवादेऽपि वीरो। यस्येषो विघ्नराजो निवसति हृदये भक्तिभाग्यस्य रुद्रः। यस्येषो विघ्नराजो निवसति हृदये भक्तिभाग्यस्य रुद्रः। यस्येषो विघ्नराजो निवसति हृदये भक्तिभाग्यस्य रुद्रः। इति संकष्टहरणं गणेशाष्टकस्तोत्रं सम्पूर्णम्।